अथा तो दोषभेदीयमध्यायं व्याख्यास्यामः इति स्महोरात्रयादयो महर्षयः पक्वाशयकटिशक्तिश्रोत्रास्थिस्पर्शनेन्द्रियं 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 स्थानं वा तस्य तत्रापि पक्वाधानं विशेषतः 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 नाभिरामाशयस्वेदोलसीकारुधिरं रसः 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 दृक्स्पर्शनं च पित्तस्य नाभिरत्र विशेषतः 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 उरः कण्ठशिरः क्लोमपर्वाण्यामाशयोरसः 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 मेदोघ्राणं च जिह्वा च कफस्य सुतरामुरः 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 प्राणादिभेदात् पञ्चात्मा वायुः प्राणोत्तरमूर्धगः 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 उरः कण्ठचरो बुद्धिर्हृदयेन्द्रियचित्तधृक् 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 ष्ठीवनक्षवथूद्गारनिश्वासान्न प्रवेशकृत् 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 उरस्थानमुदानस्य नासानाभिगलांश्चरेत् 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 वाक्प्रवृत्तिप्रयत्नोर्जाबलवर्णस्मृतिक्रियाः वाक्प्रवृत्तिप्रयत्नोर्जाबलवर्णस्मृतिक्रियः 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 व्यानोहृदयस्थितः कृत्स्नदेहचारी महाजवः व्यानोहृदयस्थितः कृत्स्नदेहचारी महाजवः व्यानोहृदयस्थितः कृत्स्नदेहचारी महाजवः व्यानोहृदयस्थितः कृत्स्नदेहचारी महाजवः
व्यानो हृदय स्थितः कृत्स्न देहचारी महाजवः व्यानो हृदय स्थितः कृत्स्न देहचारी महाजवः व्यानो हृदय स्थितः कृत्स्न देहचारी महाजवः गत्यपक्षेपणोत्क्षेपो निमेषोन्मेषणादिकाः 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 प्रायः सर्वाः क्रियास्तस्मिन् प्रतिबद्धाः शरीरिणं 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 समानोऽग्निसमीपस्थः कोष्ठे च रति सर्वतः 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 अन्नं गृह्णाति पचति विवेचयति मुञ्चति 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 अपानोपानगश्रोणीबस्तिमेढ्रो ऋगोचरः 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 शुक्रार्तवशुक्रन्मूत्रगर्भनिष्क्रमणक्रियः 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 पित्तं पञ्चात्मकं तत्र पक्वामाशयमध्यगं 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 पंचभूतात्मकत्वेपि यत्तैयस्सगुणोदयात् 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 त्यक्तद्रवत्वं पाकादिकर्मणानलशब्दितं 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 पचत्यन्नं विभजते सारकिट्टौ पृथक् तथा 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 तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहं तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहं तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहं
तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहं तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहं तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहं तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहं करोति बलदानेन पाचकन्नामतत्स्मृतं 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 करोति बलदानेन पाचकन्नामतत्स्मृतम् आमाशयाश्रयं पित्तं रञ्जकं रसरञ्जनात् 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 बुद्धिमेधाभिमानाद्यैरभिप्रेतार्थसाधनात् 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 साधकं हृद्गतं पित्तं रूपालोचनतस्मृतं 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 द्रक्स्थमालोचकं त्वक्स्थं भ्राजकं भ्राजनात्वचः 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 श्लेष्मा तु पञ्चधूरस्थः सत्रिकस्य स्ववीर्यतः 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 हृदयस्यान्नवीर्याच्च तत्स्थ एवाम्बुकर्मण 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 कफधाम्नां च शेषाणां यत्करोत्यवलम्बनं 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 कफधाम्नां च शेषाणां यत्करोत्यवलम्बनम् अतोऽवलम्बकश्लेष्मायस्त्वामाशयसंस्थितः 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 क्लेदकस्सोन्नसङ्घात क्लेदनात् रसबोधनात् क्लेदकस्सोन्नसङ्घात क्लेदनात् रसबोधनात् क्लेदकस्सोन्नसङ्घात क्लेदनात् रसबोधनात् क्लेदकस्सोन्नसङ्घात क्लेदनात् रसबोधनात् क्लेदकस्सोन्नसङ्घात क्लेदनात् रसबोधनात्
क्लेदकस्सोन्नसङ्घात क्लेदनात् रसबोधनात् क्लेदकस्सोन्नसङ्घात क्लेदनात् रसबोधनात् बोधको रसनास्थायीश्वरसंस्थोक्षतर्पणात् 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 तर्पकस्सन्धिसंश्लेषाच्छ्लेषकस्सन्धिषस्थितः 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 इति प्रायेण दोषाणां स्थानान्यविकृतात्मनम् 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 व्यापिनामपि जानीयात् कर्माणि च पृथक् पृथक् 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 उष्णेन युक्तारुक्षाद्या वायोः कुर्वन्ति सञ्चयम् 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 शीतेन कोपम् उष्णेन शमं स्निग्धादयो गुणाः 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 शीतेन युक्तास्तीक्ष्णाद्याष्टयं पित्तस्य कुर्वते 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 उष्णेन कोपं मन्दाद्याः शमं शीतोपसंविताः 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 चयो वृद्धिस्वदा शीतेन युक्ता स्निग्धाद्याः कुर्वते श्लेष्मणश्चयम् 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 उष्णेन कोपं तेनैव गुणारुक्षादयः शमम् उष्णेन कोपं तेनैव गुणारुक्षादयः शमम्
उष्णेन कोपं तेनैव गुणारूक्षादयः समम् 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 चयो वृद्धिस्वधाम्न्येव प्रद्वेषो वृद्धेतुषु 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 विपरीतगुणेच्छा च कोपस्तून्मार्गगामिता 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 लिंगानां दर्शनं स्वेषामस्वास्थ्यं रोगसंभवः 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 लिंगानां दर्शनं स्वेषामस्वास्थ्यं दोषसंभवः स्वस्थानस्थस्य समता विकारा संभवः शमः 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 क्षयप्रकोपप्रशमा वायोर्ग्रीष्मादिशत्रुषु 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 वर्षादिषु तु पित्तस्योश्लेष्मणः शिशिरादिषु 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 चीयते लघुरुक्षाभिरोषधीभिः समीरणः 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 तद्विधस्तद्विधेदेः कालस्य औष्ण्यान्न कुप्यति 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 अद्भिरम्लविपाकाभिरोषधीभिश्चितादृशम् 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 पित्तं याति जयङ्कोपन्नतु कालस्य शैत्यतः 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 पित्तं याति जयङ्कोपन्नतु कालस्य शैत्यतः
पित्तं यातिशयं तु कालस्य शैत्यतः पित्तं यातिशयं तु कालस्य शैत्यतः चीयते स्निग्धशीताभिरुदकौषधिभिः कफः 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 तुल्येऽपि काले देहे च स्कन्नत्वान्न प्रकुप्यति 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 इति कालस्वभावो यमाहारादिवशात् पुनः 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 चयादीन् यान्ति सद्योऽपि दोषाः कालेऽपि वा न तु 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 व्याप्नोति सहसा देहमापादतलमस्तकम् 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 निवर्तते तु कुपितो मलोल्पाल्पं जलौघवत् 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 नानारूपैरसङ्ख्येयैर्विकारैः कुपितामलाः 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 तापयन्ति तनुं तस्मात् तद्धेत्वा कृतिसाधनं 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 शक्यन्नैकैकशो वक्तुमतः सामान्यमुच्यते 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 दोषा एव हि सर्वेषां रोगाणामेककारणं दोषा एव हि सर्वेषां रोगाणामेककारणं दोषा एव हि सर्वेषां रोगाणामेककारणं दोषा एव हि सर्वेषां रोगाणामेककारणं
दोषा एव हि सर्वेषां रोगाणाम् इककारणं दोषा एव हि सर्वेषां रोगाणाम् इककारणं दोषा एव हि सर्वेषां रोगाणाम् इककारणं यथा पक्षी परिपतन् सर्वतः सर्वमप्यहः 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 छायामत्येतिनात्मीयां यथा वा कृत्स्नमप्यदः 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 विकारजातं त्रिविधं त्रीन् गुणान् नातिवर्तते विकारजातं त्रिविधं त्रीन् गुणान् नातिवर्तते विकारजातं विविधं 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 त्रीन् गुणान् नातिवर्तते यथा स्वधातुवैषम्य निमित्तमपि सर्वदा तथा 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 स्वधातुवैषम्य निमित्तमपि सर्वदा विकारजातं त्रीन् दोषान् तेषां कोपेतु कारणं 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 विकारजातं त्रीन् दोषान् तेषां कोपेतु कारणम् अर्थैरसात्म्यैः संयोगः कालः कर्म च दुष्कृतम् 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 हीनातिमिथ्यायोगेन भिद्यते तत्पुनस्त्रिधा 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 हीनोऽर्थेनेन्द्रियस्याल्पः संयोगस्वेन नैव वा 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 अतियोगोति संसर्गः सूक्ष्मभासुरभैरवम् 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 अत्यासन्नातिदूरस्थं विप्रियं विकृतादिच अत्यासन्नातिदूरस्थं विप्रियं विकृतादिच
अत्यासन्नातिदूरस्थं विप्रियं विकृतादिश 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 यदक्षणा वीक्ष्यते रूपं मिथ्यायोगस्य दारुणः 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 एवमत्युच्चपूत्यादीनिन्द्रियार्थान् यथा यथम् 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 विद्यात् कालस्तु शीतोष्णवर्षाभेदात् त्रिधा मतः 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 सहीनो हीन शीतादिरतियोगोऽतिलक्षणः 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 मिथ्यायोगस्तु निर्दिष्टो विपरीतस्वलक्षणः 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 कायवाक्चित्तभेदेन कर्मापि विभजेत् त्रिधा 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 कायादिकर्मणो हि न प्रवृत्तिर्हि न संज्ञकः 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 अतियोगोतिवृत्तिस्तु वेगोदीर्णधारणम् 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 विषमाङ्गक्रियारम्भपतनस्खलनादिकम् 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 भाषणं साभिभुक्तस्य रागद्वेषभयादिषु भाषणं साभिभुक्तस्य रागद्वेषभयादिषु भाषणं साभिभुक्तस्य रागद्वेषभयादिषु
भाषणं साभिभुक्तस्य रागद्वेषभयादि च भाषणं साभिभुक्तस्य रागद्वेषभयादि च भाषणं साभिभुक्तस्य रागद्वेषभयादि च भाषणं साभिभुक्तस्य रागद्वेषभयादि च कर्म प्राणातिपातादिदशधा यच्च निन्दितं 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 मिथ्यायोगस्तमस्तो सा विहवामुत्रवा कृतं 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 निदानमेतद्दोषाणां कुपितास्ते नैकधा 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 कुर्वन्ति विविधान् व्याधीन् शाखाकोष्ठास्थिसन्धिषु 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 शाखारक्तादयस्त्वक्च बाह्यरोगायनं हि तत् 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 तदाश्रयामशव्यङ्गगण्डालज्जर्बुदादयः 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 बहिर्भागाश्च दुर्नाम गुल्मशोफादयो गदाः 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 अन्तः कोष्ठो महास्रोत आमपक्वाशयाश्रयः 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 तत्स्थानाच्छर्द्यति सारकाशश्वासोदरज्वराः तत्स्थानाच्छर्द्यति सारकाशश्वासोदरज्वराः तत्स्थानाच्छर्द्यति सारकाशश्वासोदरज्वराः तत्स्थानाच्छर्द्यति सारकाशश्वासोदरज्वराः तत्स्थानाः छर्द्यति सारकाशश्वासोदरज्वराः तत्स्थानाः छर्द्यति सारकाशश्वासोदरज्वराः तत्स्थानाः छर्द्यति सारकाशश्वासोदरज्वराः अन्तर्भागञ्च शोफार्शो गुल्मविसर्पविद्रधिः
अंतर्भागंच शोफार्शो गुल्मवी सर्पविद्रधि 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 शिरोर्दयवस्त्यादिमर्माण्यस्नाञ्च सन्धयः शिरोर्दयवस्त्यादिमर्माण्यस्नाञ्च सन्धयः शिरोर्दयवस्त्यादिमर्माण्यस्नाञ्च सन्धयः शिरोर्दयवस्त्यादिमर्माण्यस्नाञ्च सन्धयः शिरोर्दयवस्त्यादिमर्माण्यस्नाञ्च सन्धयः तन्निबद्धाः शिरास्नायुकण्डराद्याश्च मध्यमः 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 रोगमार्गस्थितास्तत्र यक्ष्मपक्षपदार्दिताः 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 मूर्धादिरोगाः सन्ध्यस्थित्रिकशूलग्रहादयः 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 स्रंसव्यासव्यधस्वापोसादरुक्तोदभेदनम् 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 संगांगभंगसंकोचो वर्तहर्षणतर्षणम् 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 कंपपारुष्यसौशिर्यशोषस्पन्दनवेष्टनम् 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 स्तम्भः कषायरसतावर्णश्यावो ऋणेऽपि वा स्तम्भः कषायरसतावर्णश्यावो ऋणोऽपि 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 वा
कर्माणि वायोः पित्तस्योदाहरागोष्मपाकिताः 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 स्वेदः क्लेदः स्रुतिः कोथः सदनं मूर्च्छनं मदः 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 कटुकाम्लौरसवर्णः पाण्डुरारुणवर्जितः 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 श्लेष्मणस्नेहकाठिन्यकण्डूषितत्वगौरवम् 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 बन्धोपलेपस्तैमित्योषोफापक्त्यतिनिद्रताः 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 वर्णश्वेतो रसौ स्वादुलवणौ चिरकारिता वर्णश्वेतौ रसौ स्वादुलवणौ चिरकारिता वर्णश्वेतौ रसौ स्वादुलवणौ चिरकारिता वर्णश्वेतो रसौ स्वादुलवणौ चिरकारिता वर्णश्वेतो रसौ स्वादुलवणौ चिरकारिता वर्णश्वेतो रसौ स्वादुलवणौ चिरकारिता वर्णश्वेतो रसौ स्वादुलवणौ चिरकारिता इत्यशेषामयव्यापि यदुक्तं दोषलक्षणम् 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 दर्शनाद्यैरवहितस्तत्सम्यगुपलक्षयेत् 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 व्याध्यवस्थाविभागज्ञः पश्यन्नार्तान् प्रदक्षिणम् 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 अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी
अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी रत्नादिसदसज्ञानं न शास्त्रादिव जायते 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 दृष्टापचारजः कश्चित् कश्चित् पूर्वापराधजः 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 तत्संकराद्भवत्यन्यो व्याधिरेवन्त्रधा स्मृतः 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 यथा निदानन्दोषोत्थः कर्मजो हेतुभिर्विना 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 महारम्भोल्पके हेतावातङ्को दोषकर्मजः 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 विपक्षशीलनात् पूर्वः कर्मजः कर्मसंक्षयात् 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 गच्छत्युभयजन्मातु दोषकरमक्षयात् क्षयं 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 द्विविधा स्वपरतन्त्रत्वात् व्याधयोन्त्याः पुनर्द्विधा द्विधा स्वपरतन्त्रत्वाद् व्याधयोन्त्याः पुनर्द्विधा द्विधा स्वपरतन्त्रत्वाद् व्याधयोन्त्याः पुनर्द्विधा द्विधा स्वपरतन्त्रत्वाद् व्याधयोन्त्याः पुनर्द्विधा द्विधा स्वपरतन्त्रत्वाद् व्याधयोन्त्याः पुनर्द्विधा
द्विधा स्वपरतन्त्रत्वाद् व्याधयोऽन्त्याः पुनर्द्विधाय द्विधा स्वपरतन्त्रत्वाद् व्याधयोऽन्त्याः पुनर्द्विधाय पूर्वजाः पूर्वरूपाख्या जाताः पश्चादुपद्रवाः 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 यथा स्वजन्मोपशयाः स्वतन्त्राः स्पष्टलक्षणाः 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 विपरीतास्ततोऽन्ये तु विद्यादेवं मूलानपि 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 तान् लक्षयेदवहितो विकुर्वाणान् प्रतिज्वरं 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 तेषां प्रधानप्रशमे प्रशमो शाम्यतस्तथा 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 पश्चाच्चिकित्सेत्तूर्णं वा बलवन्तमुपद्रवं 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 व्याधिक्लिष्टशरीरस्य पीडाकरतरो हि सः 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 विकारनामा कुशलो न जर्ह्यात् कदाचन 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 न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः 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 स एव कुपितो दोषः समुत्थानविशेषतः स एव कुपितो दोषः समुत्थानविशेषतः
स एव कुपितो दोषः समुत्थानविशेषतः स एव कुपितो दोषः समुत्थानविशेषतः स एव कुपितो दोषः समुत्थानविशेषतः स एव कुपितो दोषः समुत्थानविशेषतः स एव कुपितो दोषः समुत्थानविशेषतः स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून् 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 तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च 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 बुद्ध्वा हेतुविशेषांश्च शीघ्रं कुर्यादुपक्रमम् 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 दूष्यन्देशं बलं कालमनलं प्रकृतिं वयः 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 सत्वं सात्म्यं तथाहारमवस्थाश्च पृथग्विधाः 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 सूक्ष्मसूक्ष्माः समीक्ष्यैषां दोषौषधनिरूपणे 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 यो वर्तते चिकित्सायान्न सस्खलति जातुजित् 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 गुरुवल्पव्याधिसंस्थानं सत्त्वदेहबलाबलात् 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 दृश्यतेऽप्यन्यथाकारं तस्मिन् अवहितो भवेत् दृश्यतेऽप्यन्यथाकारं तस्मिन् अवहितो भवेत्
दृश्यतेऽप्यन्यथाकारं तस्मिन्नपहितो भवेत् दृश्यतेऽप्यन्यथाकारं तस्मिन्नपहितो भवेत् दृश्यतेऽप्यन्यथाकारं तस्मिन्नपहितो भवेत् दृश्यतेऽप्यन्यथाकारं तस्मिन्नपहितो भवेत् गुरुं लघुमिति व्याधिं कल्पयंस्तु भिषग्ब्रुवः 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 अल्पदोषाकलनया पथ्ये विप्रतिपद्यते अल्पदोषाकलनया पथ्ये विप्रतिपद्यते अल्पदोषाकलनया पथ्ये विप्रतिपद्यते अल्पदोषाकलनया पथ्ये विप्रतिपद्यते ततोऽल्पमल्पवीर्यं वा गुरुव्याधौ प्रयोजितं ततोऽल्पमल्पवीर्यं वा गुरुव्याधौ प्रयोजितं ततोऽल्पमल्पवीर्यं वा गुरुव्याधौ प्रयोजितं ततोऽल्पमल्पवीर्यं वा गुरुव्याधौ प्रयोजितं ततोऽल्पमल्पवीर्यं वा गुरुव्याधौ प्रयोजितम् उदीरयेत्रान् रोगान् संशोधनमयो गतः उदीरयेत्रां रोगान् संशोधनमयो गतः उदीरयेत्रां रोगान् संशोधनमयो गतः उदीरयेत्रान् रोगान् संशोधनमयो गतः उदीरयेत्रान् रोगान् संशोधनमयो गतः शोधनं त्वतियोगेन विपरीतं विपर्यये शोधनं त्वतियोगेन विपरीतं विपर्यये शोधनं त्वतियोगेन विपरीतं विपर्यये शोधनं त्वतियोगेन विपरीतं विपर्यये क्षणयान्नमलानेव केवलं वपुरस्यति क्षणयान्नमलानेव केवलं वपुरस्यति क्षणयान्नमलानेव केवलं वपुरस्यति क्षणयान्नमलानेव केवलं वपुरस्यति अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा तथा युञ्जीत भयषज्जमारोग्याय यथा ध्रुवं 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 वक्ष्यन्ते तः परं दोषा वृद्धिक्षय विभेदतः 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 पृथक् त्रीन् विद्धि संसर्गस्त्रिधा तत्र तु तान्नव पृथक् त्रीन् विद्धि संसर्गस्त्रिधा तत्र तु तान्नव पृथक् त्रीन् विद्धि संसर्गस्त्रिधा तत्र तु तान्नव त्रीनेव समया वृद्ध्या षडेकस्यातिशायने त्रीनेव समया वृद्ध्या षडेकस्यातिशायने त्रीनेव समया वृद्ध्या षडेकस्यातिशायने त्रयोदश समस्तेषु षड्द्वेकातिशयेन तु त्रयोदश समस्तेषु षड्द्वेकातिशयेन तु त्रयोदश समस्तेषु षड्द्वेकातिशयेन तु एकं तुल्याधिकैः षट्च तारतम्यविकल्पनात् एकं तुल्याधिकैः षट्च तारतम्यविकल्पनात् एकं तुल्याधिकैः षट्च तारतम्यविकल्पनात् पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः पञ्चविंशतिमित्येवं वृद्धैः
क्षीणैश्च तावतः एकैकवृद्धिसमताक्षये षट्ते पुनश्च षट् एकैकवृद्धिसमताक्षये षट्टे पुनश्च षट् एकैकवृद्धिसमताक्षये षट्टे पुनश्च षट् एकक्षयद्वन्द्ववृद्ध्या सविपर्यययापिते एकक्षयद्वन्द्ववृद्ध्या सविपर्यययापिते एकक्षयद्वन्द्ववृद्ध्या सविपर्यययापिते भेदाद्विषष्टिर्निर्दिष्टाः त्रिषष्टः स्वास्थ्यकारणम् भेदाद्विषष्टिर्निर्दिष्टाः त्रिषष्टः स्वास्थ्यकारणम् भेदाद्विषष्टिर्निर्दिष्टाः त्रिषष्टः स्वास्थ्यकारणम् संसर्गाद्रसरुधिरादिभिस्तथैषां संसर्गाद्रसरुधिरादिभिस्तथैषां दोषांस्तु क्षयसमता विवृद्धिभेदैः दोषांस्तु क्षयसमता विवृद्धिभेदैः आनन्त्यन्तरतमयोगतश्च यातान् आनन्त्यन्तरतमयोगतश्च यातान् जानीयादवहितमानसो यथा स्वं जानीयादवहितमानसो यथा स्वं जानीयादवहितमानसो यथा स्वम् इति श्रीवैद्यपतिसिंहगुप्तसून श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने दोषभेदीयो नाम द्वादशः अथातो दोषोपक्रमणीयमध्यायं व्याख्यास्यामः इति स्महुरात्र्यादयो महर्षयः वातस्योपक्रमस्नेहः।